सूत उवाच एकदा तीर्थयात्रायां व्रजन् पराशरो मुनिः आजगाम महातेजाः कालिन्द्यास्तडमुत्तमं निषादमोह धर्मात्मा कुर्वन्दं भोजनं तदा प्रापयस्व परम्पारं कालिन्द्या उडुपेन मां दाशश्रुत्वा मुनेर्वाक्यं कुर्वाणो भोजनं तडे उवाच तां सुधां बालां मत्स्यगन्धां मनोरमाम् उडुपेन मुनिं बाले परं पारं नयस्वः गन्धुकामोऽस्ति धर्मात्मा तापसोऽयं शुचिस्मिते इत्युक्ता सा तदा पित्रा मत्स्यगन्धादवासवी उडुपे मुनिसानीसीनं सवाहयन्ति भामिनी व्रजन् सूर्यः सुधातो ये भावित्वा दैवयोगदः कामार्तस्तु मुनि जादो दृष्ट्वा तां चारुलोचनाम् गृहीतु कामसमुर्निर्दा दृष्ट्वा व्यञ्जितयौवनां दक्षिणेन करेणैनाम् अस्पृशत् दक्षिणे करे तमुवासितापाङ्गी स्मितपूर्वमिदं वजः कुलस्य सदृशं वः किं श्रुतस्य तपःसच्च किं त्वं वै वसिष्ठदायादः कुलशीलसमन्वितः किं चिकीर्षसि धर्मज्ञ मन्मथेन प्रपीडितः दुर्लभं मानुषं जन्म भुवि ब्राह्मणसत्तम तत्रापि दुर्लभं मन्ये ब्राह्मणत्वं विशेषतः कुलेन शीलेन तदा श्रुतेन द्विजोतमस्त्वं किल धर्मविच्च अनार्यभावं कथमागतोऽसि विप्रेन्द्र मां वीक्ष्य च मीनगन्धाम् मदीये शरीरे द्विजामोकबुद्धे शुभं किं समालोक्य पाणिं गृहीतुं समीपं समायासि कामातुरत्वं कथं नाभिजानासि धर्मं स्वकीयम् अहो मन्दबुद्धिर्द्विजोऽयं गृहीष्यन् जले मग्न एवाद्य मां वै गृहीत्वा मनोव्याकुलं पञ्चबाणादिविद्धं न कोऽपीह शक्तप्रदीपं हि कर्तुम् इति सञ्चिन्त्य सा बाला तमुवाच महामुनिं धैर्यं कुरु महाभाग परं पारं नयामि वै सूत उवाच पराशरस्तु तच्छ्रुत्वा वचनं हितपूर्वकं करं त्यक्त्वा स्थितस्तत्र सिन्धोपारङ्गतः पुनः मत्स्यगन्धां प्रजग्राह मुनिकामातुरस्तदा वेपमाना तु कासन्या तमुवाच पुरस्थितं दुर्गन्धाहं मुनिश्रेष्ठ कथं त्वं नोपशङ्कसे समानरूपयो काम संयोगस्तु सुखावहः इत्युक्तेन तु का सा कन्या क्षणमात्रेण भामिनी कृदायोजनगन्धादु स्वरूपा च वरानना मृगनाभिः सुगन्धां तां कृत्वा कान्तां मनोहरां जग्राह दक्षिणे पाणौ मुनिर्मन्मथपीडितः गृहीतु कामं तं प्राह नाम्ना सत्यवती शुभा मुने पश्यति लोकोऽयं पिता चैव तटस्थितः पशुधर्मो न मे प्रीतिं जनयत्यदि दारुणः प्रदिशस्व मुनिश्रेष्ठ यावद्भवति यामिनी रात्रौ व्यवाय उद्दिष्टो दिवानं मनुजस्य हि दिवासङ्गो महान् दोषः पश्यन्ति किल मानवाः कामं यच्च महाबुद्धे लोकनिन्दा दुरासदा तच्छ्रुत्वा वचनं तस्य युक्तमुक्तं मुदारधीः निहारं कल्पयामास शीघ्रं पुण्यबलेन वै निहारे च समुत्पन्ने तडेतिदमसायुधे कामिनी तं मुनिं प्राह मृदुपूर्वमिदं वजः कन्याकं द्विजशार्दूल भुक्त्वा गन्धासि कामदः अमोघवीर्यस्तं ब्रह्मन् काकधर्मे भवेदिति पितिरं किं ब्रमीभिर्द्य सगर्भा चेद्भवाम्यहं त्वं गमिष्यसि भुक्त्वा मां किं करोमि वदस्व तद् पराशर उवाच कान्तेद्यमत्प्रियं कृत्वा कन्यैव त्वं भविष्यसि पृण्णिष्वच्च वरं भीरु यं त्वमिच्छसि भामिनी सत्यवत्युवाच यदा मे पितरौ लोके न जानीतौ हि मानद कन्याव्रतं न मे हन्या तदा कुरु द्विजोत्तम पुत्रश्च त्वत्समः कामं भवेदद्भुतवीर्यवान् गण्डोदं सर्वदा मे स्याद्यौवनं न चवं नवं नवं पराशर उवाच शृणु सुन्दरि
पुत्रस्ते विश्वंशः सम्भवः शुचिः भविष्यदिच्च विख्यात त्रैलोक्यवरवर्णिनी केनचित् कारणेनाहं चादकामातुरस्त्वयि कदाविच्च नमो सम्मोहो भूतपूर्वो वरानने दृष्ट्वा चावत्सरसां रूपं सदेकं धैर्यमावहं दैवयोगेन वीक्ष्य त्वां कामस्य वशगो भवं तत्किञ्चित् कारणं विद्धि दैवं हि दुरतिक्रमं दृष्ट्वा चादिदुर्गन्धां त्वां कथं मोहमाप्नुयां पुराणकर्ता पुत्रस्ते भविष्यति वरानने वेदविद्भागकर्ता च ख्यातश्च भुवनत्रये सूत उवाच इत्युक्त्वा तं वशं यादां भुक्त्वा मुनिसत्तमः जगामतरसान्वाद काळिन्दी सलिले मुनिः सापि सत्यवती जाता सद्यो गर्भवती सती सुषुवे यमुनाद्वीपे पुत्रं काममिवापरं जातमात्रस्तु तेजस्वी तामुवाजस्व मातरं तपस्यैव मनः कृत्वा विविशे चादिवीर्यवान् गच्छ मादर्यदा कामं गच्छाम्यमहदं मरं तपः कर्तुं महाभागे दर्शयिष्यामि वै स्मृतः मादर्यदभवेत् कार्यं तव किञ्चिदनुत्तमं स्मर्तव्योऽहं तदा शीघ्रम् आगमिष्यामि भामिनी स्वस्ति तेस्तु गमिष्यामि त्यक्त्वा चिन्तां सुखं वस इत्युक्त्वा निर्यय उवास सा विप्रत्रन्दिकं गता द्वीपे न्यस्ततया बाल तस्माद्वैपायनोऽभवत् जातमात्रो जगामाशु वृद्धिं विश्वंशयो गतः तीर्थे तीर्थे कृतस्नानश्चारारब्धव उत्तमम् एवं द्वैपायनो जज्ञे सत्यवत्यां पराशरात् चकार वेदशाखाश्च प्राप्तं ज्ञात्वा कलेर्युगं वेदविस्तारकरणात् व्यासनाम्ना भवन्मुनिः पुराणसंहिताचक्रे महाभारतमुत्तमं शिष्यानध्यापयामास वेदान् कृत्वा विभागशः सुमन्तुं जैनिमीं पैलं वैशम्पायनमेव च असिदं देवलं चैव शुगं चैव स्वमात्मजम् एतच्चक्कदिदं सर्वं कारणं मुनिसत्तमाः सूत उवाच सत्यव्यता सुतस्याभि समुत्पत्तिस्तदा शुभा संश्रयात्र न कर्तव्यः सम्भवे मुनिसत्तमाः महतां चरिते चैव गुणाग्राह्या मुनेरिति कारणा च समुत्पत्तिः सत्यवत्या च शोदरे पराशरेण संयोगः पुनः शान्तनुना कथा अन्यदा तु मुने चित्तं कथं कामाकुलं भवेत् अनार्यजुष्टं धर्मज्ञः कृतवान् स कथं मुनिः स कारणेमुत्पत्तिः कथिताश्चर्यकारिणी श्रुत्वा पापा च निर्मुक्तो नरो भवति सर्वदा य एतत् शुभमाख्यानं शृणोति श्रुतिमान् नरः न दुर्गतिमाप्नोति सुखभवति सर्वदा इति श्रीमद् श्रीदेवी भागवते द्वितीयस्कन्धे द्वितीयोऽध्यायः। थैंक यू।